समृद्धिकर्षा काला तदात्ममनसीति जगत्त्रयानि यस्मात् भवन्ति विभवन्ति विशन्ति यंचा गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुदेशसविता सकलग्रहाणां राजा समस्तसुरमूर्तिरचेततेजा यस्यामृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोत्थापनिचया श्रुतया तपांसि ब्रह्मादितीतपदगावदलयसगीहा यदतमात्रविभवप्रकटप्रभा गोविन्दमादिपुरुषं तमहं भजामि सद्वयमाल्यवंशी रत्नायुधं प्रणयके कलाविलासं श्यामं विभङ्गललितं नियमितप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं चिरन्ति आनन्दचिन्मय सद्गुणविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपं भाज्यं पुराणपुरुषं भवयौवनं च वेदेषु दुर्लभमदुर्लभमानभक्तो गोविन्दमादिपुरुषं